श्रीमहालक्ष्मी ललिता स्तोत्रम् ध्यानं चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी जगन्माता जीवदात्री नारायणी परमेश्वरी व्यूहतेजोमयी ब्रह्मानन्दिनी हरिसुन्दरी पाशाङ्कुशेक्षुकोदण्ड पद्ममालालसत्करा दृष्ट्वा तां मुहुर्देवाः प्रणेमुर्विगतज्वराः तुष्टुवुः श्रीमहालक्ष्मीं ललितां वैष्णवीं परां श्रीदेवा ऊचुः जय लक्ष्मी जगन्मातः जय लक्ष्मी परात्परे जय कल्याणनिलये जय सर्वकलात्मिके जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परमात्मिके जय नारायणी शान्ते जय श्रीललिते रमे जय श्री विजये देवीश्वरि श्रीदे जयार्धिदे नमः सहस्रशीर्षायै सहस्राननलोचने नमः सहस्रहस्ताब्ज पादपङ्कजशोभिते अणोरणुतरे लक्ष्मी महतोऽपि महीयसी अतलं ते स्मृतौ पादौ वितलं जानुनी तव रसातलं कटिस्थे च कुच्छिस्थे पृथिवीमता हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतं दृशश्चन्द्रार्कदहना दिशः कर्णाभुजः सुराः मरुतस्तु तवोक्ष्वासा वाचस्ते श्रुतयो मताः क्रीडाते लोकरचना सखाते परमेश्वरः आहारस्ते सदानन्दो वासस्ते हृदयो हरेः दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते शिरोरुहा घनास्ते वै तारकाः कुसुमानि ते धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव यमाश्च नियमाश्चापि करपादनखास्तव स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ प्राणायामस्तव श्वासो रसना ते सरस्वती महेरुहास्तेऽङ्गुरुहाः प्रभातं वसनं तव आदौ दया धर्मपत्नी ससर्ज निखिलाः प्रजाः हृतस्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा इदानीं दृश्यसे ब्राह्मी नारायणी प्रियशङ्करी नमस्तस्यै महालक्ष्म्यै गजमुख्यै नमो नमः सर्वशक्त्यै सवद्धात्र्यै महालक्ष्म्यै नमो नमः या ससर्ज विराजं च ततोजं विष्णुमीश्वरं रुद्रं तथा सुराग्रयांश्च तस्यै लक्ष्म्यै नमो नमः त्रिगुणायै निर्गुणायै हरिण्यै ते नमो नमः यन्त्रतन्त्रात्मिकायै ते जगन्मात्रे नमो नमः वाग्विभूत्यै गुरुतन्वै महालक्ष्म्यै नमो नमः कंभरायै सर्वविद्याभरायै ते नमो नमः जया ललिता पाञ्चाली रमा तन्वै नमो नमः पद्मावती रमाहंसे सुगुणज्ञाश्रियै नमः नमः स्तुता प्रसन्नै वञ्छन्दयामास सद्वरैः फलश्रुतिः श्रीलक्ष्मी उवाच स्तावकामे भविष्यन्ति श्रीयशो धर्मसंभृताः विद्याविनयसम्पन्ना निरोगा दीर्घजीविनः पुत्रमित्रकलत्राढ्या भविष्यन्ति सुखसम्पदः पठनाच्छ्रवणादस्य शत्रुभीतिर्विनश्यति राजभीतिः कदनानि विनश्यन्ति न संशयः भुक्तिं मुक्तिं भाग्यवृद्धिमुत्तमां च लभेन्नरः भुक्तिं मुक्तिं भाग्यवृद्धिमुत्तमां च लभेन्नरः। श्रीमहालक्ष्मी ललिता स्तोत्रं सम्पूर्णम्। श्रीलक्ष्मी कवचं श्रीगणेशाय नमः। विनियोगः ओम अस्य श्रीलक्ष्मी कवच स्तोत्रस्य
श्री ईश्वरो देवता अनुष्टुप् छन्दः श्रीलक्ष्मीप्रीत्यर्थे पाठे विनियोगः। ॐ लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी रामपत्नी तु प्रत्यङ्गे सदावतु समेश्वरी विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री पाशाक्षमालिनी शुभा हरिप्रिया हरिरामा जयङ्करी महोदरी कृष्णपारायणा देवी श्रीकृष्णमनमोहिनी जयङ्करी महारौद्री सिद्धिदात्री शुभङ्करी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमुच्यतु। कवचं तन्महापुण्यं यः पठेद्भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात्। एतत् कवचस्य पठनं धनपुत्रविवर्धनं भीतिर्विनाशनं चैव त्रिषु लोकेषु कीर्तितं। भूर्जपत्रे समालिख्य रोचना कुङ्कुमेन तु धारणाद्गलदेशे च सर्वसिद्धिर्भविष्यति। अपुत्रो लभते पुत्र धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः। गर्भिणी लभते पुत्रं बन्ध्या च गर्भिणी भवेत् धारयेद्यपि कण्ठे च अथवा वामबाहुके। यः पठेन्नियतां भक्त्या स एष विष्णुवद्भवेत्। मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले। पठेद्वा पाठयेद्वापि शृणुयाच्छ्रावयेद्यपि सर्वपापविमुक्तस्तु लभते परमां गतिं। सङ्कटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनाद्धारणादस्य जयमाप्नोति निश्चितम्। अपुत्रा च तथा बन्ध्या त्रिपक्षं शृणुयाद्यपि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनं। शृणुयाद्यः शुद्धबुद्ध्या 2 मासौ विप्रवक्त्रतः सर्वान् कामान् अवाप्नोति सर्वबन्धाद् विमुच्यते। मृतवत्सा जीववत्सा 3 मासं श्रवणं यदि रोगी रोगाद् विमुच्येत पठनान् मासमध्यतः। लिखित्वा भूर्जपत्रे च अथवा ताडपत्रके स्थापयेन्नियतं गेहे नाग्निचौरभयं क्वचित्। शृणुयाद्धारयेद्वापि पठेद्वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवताः। बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी आद्याशक्तिर्महालक्ष्मीर्भक्तानुग्रहकारिणी। धारके पाठके चैव निश्चला निवसे ध्रुवम् धारके पाठके चैव निश्चला निवसे ध्रुवम्। इति तन्त्रोक्तं लक्ष्मीकवचं सम्पूर्णम्। श्रीसूक्तम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। तां म आवह जातवेदो लक्ष्मीमनपगामिनीं। यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम्। अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं। श्रियं देवीमुपह्वये श्रीर्मा देवी जुषताम्। कांसोस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं। पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां। तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां ऋणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः। तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः। उपैतु मां देवसखः कीर्तिश्च मणिनासः। प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। क्षुत्पिपाशामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम्। अभूतिमसमृद्धिं च सर्वां निर्णुद मे गृहात्।
गन्धद्वारां दुराधर्षां नित्यपुष्टाङ्करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि शम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिकिलितवसमे गृहे निचदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह आर्द्रां यः कर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो स्वान्विन्देयं पुरुषानहं यः शुचिप्रयतो भूत्वा जुह्यादाज्यमन्वहं श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रीसूक्तमहामन्त्रं सम्पूर्णं श्रीमहालक्ष्मीललितास्तोत्रं ध्यानं चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी जगन्माता जीवदात्री नारायणी परमेश्वरी व्यूहतेजोमयी ब्रह्मानन्दिनी हरिसुन्दरी पाशाङ्कुशेक्षुकोदण्ड पद्ममालालसत्करा दृष्ट्वा तां मुहुर्देवाः प्रणेमुर्विगतज्वराः तुष्टुवुः श्रीमहालक्ष्मीं ललितां वैष्णवीं परां श्रीदेवा ऊचुः जय लक्ष्मी जगन्मातः जय लक्ष्मी परात्परे जय कल्याणनिलये जय सर्वकलात्मिके जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परमात्मिके जय नारायणी शान्ते जय श्रीललिते रमे जय श्री विजये देवीश्वरि श्रीदे जयार्धिदे नमः सहस्रशीर्षायै सहस्राननलोचने नमः सहस्रहस्ताब्जपादपङ्कजशोभिते अणोरणुतरे लक्ष्मी महतोऽपि महीयसी अतलं ते स्मृतौ पादौ वितलं जानुनी तव रसातलं कटिस्थे च कुच्छिस्थे पृथिवीमता हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतं दृशश्चन्द्रार्कदहना दिशः कर्णाभुजः सुराः मरुतस्तु तवोक्ष्वासा वाचस्ते श्रुतयो मताः क्रीडाते लोकरचना सखाते परमेश्वरः आहारस्ते सदानन्दो वासस्ते हृदयो हरेः दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते शिरोरुहाघनास्ते वैतारकाः कुसुमानि ते धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव यमाश्च नियमाश्चापि करपादनखास्तव स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ प्राणायामस्तव श्वासो रसना ते सरस्वती महेरुहास्तेऽङ्गुरुहाः प्रभातं वसनं तव आदौ दया धर्मपत्नी ससर्ज निखिलाः प्रजाः हृतस्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा इदानीं दृश्यसे ब्राह्मी नारायणी प्रियशङ्करी नमस्तस्यै महालक्ष्म्यै गजमुख्यै नमो नमः सर्वशक्त्यै सवद्धात्र्यै महालक्ष्म्यै नमो नमः या ससर्ज विराजं च ततोजं विष्णुमीश्वरं रुद्रं तथा सुराग्रयांश्च तस्यै लक्ष्म्यै नमो नमः त्रिगुणायै निर्गुणायै हरिण्यै ते नमो नमः यन्त्रतन्त्रात्मिकायै ते जगन्मात्रे नमो नमः वाग्विभूत्यै गुरुतन्वै महालक्ष्म्यै नमो नमः
कम्भरायै सर्वविद्याभरायै ते नमो नमः। जया ललिता पाञ्चाली रमा तन्वै नमो नमः। पद्मावती रमा हंसे सुगुणज्ञाश्रियै नमः। नमः स्तुता प्रसन्नै वञ्छन्दयामास सद्वरैः फलश्रुतिः। श्रीलक्ष्मी उवाच स्तावकामे भविष्यन्ति श्रेयसो धर्मसंभृताः विद्याविनयसम्पन्ना निरोगा दीर्घजीविनः। पुत्रमित्रकलत्राढ्या भविष्यन्ति सुखसम्पदः। पठनाच्छ्रवणादस्य शत्रुभीतिर्विनश्यति। राजभीतिः कदनानि विनश्यन्ति न संशयः। भुक्तिं मुक्तिं भाग्यवृद्धिमुत्तमां च लभेन्नरः। भुक्तिं मुक्तिं भाग्यवृद्धिमुत्तमां च लभेन्नरः। श्रीमहालक्ष्मीललिता स्तोत्रं सम्पूर्णम्। श्रीलक्ष्मीकवचं श्रीगणेशाय नमः। विनियोगः। ॐ अस्य श्रीलक्ष्मीकवचस्तोत्रस्य श्री ईश्वरो देवता अनुष्टुप् छन्दः। श्रीलक्ष्मीप्रीत्यर्थे पाठे विनियोगः। ॐ लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः। नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी। रामपत्नी तु प्रत्यङ्गे सदावतु समेश्वरी। विशालाक्षी योगमाया कौमारी चक्रिणी तथा। जयदात्री धनदात्री पाशाक्षमालिनी शुभा। हरिप्रिया हरिरामा जयङ्करी महोदरी। कृष्णपारायणा देवी श्रीकृष्णमनमोहिनी। जयङ्करी महारौद्री सिद्धिदात्री शुभङ्करी। सुखदा मोक्षदा देवी चित्रकूटनिवासिनी। भयं हरतु भक्तानां भवबन्धं विमुच्यतु। कवचं तन्महापुण्यं यः पठेद्भक्तिसंयुतः। त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात्। एतत् कवचस्य पठनं धनपुत्रविवर्धनम्। भीतिर्विनाशनं चैव त्रिषु लोकेषु कीर्तितम्। भूर्जपत्रे समालिख्य रोचना कुङ्कुमेन तु। धारणाद्गलदेशे च सर्वसिद्धिर्भविष्यति। अपुत्रो लभते पुत्र धनार्थी लभते धनं। मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः। गर्भिणी लभते पुत्रं बन्ध्या च गर्भिणी भवेत्। धारयेद्यपि कण्ठे च अथवा वामबाहुके। यः पठेन्नियतां भक्त्या स एष विष्णुवद्भवेत्। मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले। पठेद्वा पाठयेद्वापि शृणुयाच्छ्रावयेद्यपि। सर्वपापविमुक्तस्तु लभते परमां गतिम्। सङ्कटे विपदे घोरे तथा च गहने वने। राजद्वारे च नौकायां तथा चारणमध्यतः। पठनाद्धारणादस्य जयमाप्नोति निश्चितम्। अपुत्रा च तथा बन्ध्या त्रिपक्षं शृणुयाद्यपि। सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनं। शृणुयाद्यः शुद्धबुद्ध्या 2 मासौ विप्रवक्त्रतः। सर्वान् कामान् अवाप्नोति सर्वबन्धाद्विमुच्यते। मृतवत्सा जीववत्सा 3 मासं श्रवणं यदि। रोगी रोगाद्विमुच्येत पठनान्मासमध्यतः। लिखित्वा भूर्जपत्रे च अथवा ताडपत्रके। स्थापयेन्नियतं गेहे नाग्निचौरभयं क्वचित्। शृणुयाद्धारयेद्वापि पठेद्वा पाठयेदपि। यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवताः। बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी। आद्याशक्तिर्महालक्ष्मीर्भक्तानुग्रहकारिणी। धारके पाठके चैव निश्चला निवसे ध्रुवम्। धारके पाठके चैव निश्चला निवसे ध्रुवम्। इति तन्त्रोक्तं लक्ष्मीकवचं सम्पूर्णम्। श्रीसूक्तम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां
चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवी जुषताम् कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां ऋणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिनासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपाशामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टाङ्करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि शम्भवकर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिकिलितवसमे गृहे निचदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो स्वान्विन्देयं पुरुषानहम् यः शुचिप्रयतो भूत्वा जुह्यादाज्यमन्वहम् श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रीसूक्तमहामन्त्रं सम्पूर्णं श्रीमहालक्ष्मीललितास्तोत्रम् ध्यानं चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी जगन्माता जीवदात्री नारायणी परमेश्वरी व्यूहतेजोमयी ब्रह्मानन्दिनी हरिसुन्दरी पाशाङ्कुशेक्षुकोदण्ड पद्ममालालसत्करा दृष्ट्वा तां मुहुर्देवाः प्रणेमुर्विगतज्वराः तुष्टुवुः श्रीमहालक्ष्मीं ललितां वैष्णवीं परां श्रीदेवा ऊचुः जय लक्ष्मी जगन्मातः जय लक्ष्मी परात्परे जय कल्याणनिलये जय सर्वकलात्मिके जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परमात्मिके जय नारायणी शान्ते जय श्रीललिते रमे जय श्री विजये देवीश्वरि श्रीदे जयार्धिदे नमः सहस्रशीर्षायै सहस्राननलोचने नमः सहस्रहस्ताब्जपादपङ्कजशोभिते अणोरणुतरे लक्ष्मी महतोऽपि महीयसी अतलं ते स्मृतौ पादौ वितलं जानुनी तव रसातलं कटिस्थे च कुच्छिस्थे पृथिवीमता हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतं दृशश्चन्द्रार्कदहना दिशः कर्णाभुजः सुराः मरुतस्तु तवोक्ष्वासा वाचस्ते श्रुतयो मताः क्रीडाते लोकरचना सखा ते परमेश्वरः आहारस्ते सदानन्दो वासस्ते हृदयो हरेः दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते
शिरोरुहा घनास्ते वै तारकाः कुसुमानि ते धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव यमाश्च नियमाश्चापि करपादनखास्तव स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ प्राणायामस्तव श्वासो रसना ते सरस्वती महेरुहास्तेऽङ्गुरुहाः प्रभातं वसनं तव आदौ दया धर्मपत्नी ससर्ज निखिलाः प्रजाः हृतस्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा इदानीं दृश्यसे ब्राह्मी नारायणी प्रियशङ्करी नमस्तस्यै महालक्ष्म्यै गजमुख्यै नमो नमः सर्वशक्त्यै सवद्धात्र्यै महालक्ष्म्यै नमो नमः या ससर्ज विराजं च ततोजं विष्णुमीश्वरं रुद्रं तथा सुराग्रयांश्च तस्यै लक्ष्म्यै नमो नमः त्रिगुणायै निर्गुणायै हरिण्यै ते नमो नमः यन्त्रतन्त्रात्मिकायै ते जगन्मात्रे नमो नमः वाग्विभूत्यै गुरुतन्वै महालक्ष्म्यै नमो नमः कंभरायै सर्वविद्याभरायै ते नमो नमः जया ललिता पाञ्चाली रमा तन्वै नमो नमः पद्मावती रमाहंसे सुगुणज्ञाश्रियै नमः नमः स्तुता प्रसन्नै वञ्छन्दयामास सद्वरैः फलश्रुतिः श्रीलक्ष्मी उवाच स्तावकामे भविष्यन्ति श्रीयशो धर्मसंभृताः विद्याविनयसम्पन्ना निरोगा दीर्घजीविनः पुत्रमित्रकलत्राढ्या भविष्यन्ति सुखसम्पदः पठनाच्छ्रवणादस्य शत्रुभीतिर्विनश्यति राजभीतिः कदनानि विनश्यन्ति न संशयः भुक्तिं मुक्तिं भाग्यवृद्धिमुत्तमां च लभेन्नरः भुक्तिं मुक्तिं भाग्यवृद्धिमुत्तमां च लभेन्नरः। श्रीमहालक्ष्मीललिता स्तोत्रं सम्पूर्णम्। श्रीलक्ष्मीकवचं श्रीगणेशाय नमः। विनियोगः। ओम अस्य श्रीलक्ष्मीकवचस्तोत्रस्य श्री ईश्वरो देवता अनुष्टुप् छन्दः श्रीलक्ष्मीप्रीत्यर्थे पाठे विनियोगः। ओम लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी रामपत्नी तु प्रत्यङ्गे सदावतु समेश्वरी विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री पाशाक्षमालिनी शुभा हरिप्रिया हरिरामा जयंकरी महोदरी कृष्णपारायणा देवी श्रीकृष्णमनमोहिनी जयंकरी महारौद्री सिद्धिदात्री शुभंकरी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमुच्यतु। कवचं तन्महापुण्यं यः पठेद्भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात्। एतत् कवचस्य पठनं धनपुत्रविवर्धनं भीतिर्विनाशनं चैव त्रिषु लोकेषु कीर्तितं। भूर्जपत्रे समालिख्य रोचना कुङ्कुमेन तु धारणाद्गलदेशे च सर्वसिद्धिर्भविष्यति। अपुत्रो लभते पुत्र धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः। गर्भिणी लभते पुत्रं बन्ध्या च गर्भिणी भवेत् धारयेद्यपि कण्ठे च अथवा वामबाहुके। यः पठेन्नियतां भक्त्या स एष विष्णुवद्भवेत्। मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले। पठेद्वा पाठयेद्वापि शृणुयाच्छ्रावयेद्यपि सर्वपापविमुक्तस्तु लभते परमां गतिं। संकटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा चारणमध्यतः
पठनाद्धारणादस्य जयमाप्नोति निश्चितम्। अपुत्रा च तथा बन्ध्या त्रिपक्षं शृणुयाद्यपि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनं। शृणुयाद्यः शुद्धबुद्ध्या 2 मासौ विप्रवक्त्रतः सर्वान् कामान् अवाप्नोति सर्वबन्धाद् विमुच्यते। मृतवत्सा जीववत्सा 3 मासं श्रवणं यदि रोगी रोगाद् विमुच्येत पठनान् मासमध्यतः लिखित्वा भूर्जपत्रे च अथवा ताडपत्रके स्थापयेन्नियतं गेहे नाग्निचौरभयं क्वचित्। शृणुयाद्धारयेद्वापि पठेद्वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवताः। बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी आद्याशक्तिर्महालक्ष्मीर्भक्तानुग्रहकारिणी। धारके पाठके चैव निश्चला निवसे ध्रुवम्। धारके पाठके चैव निश्चला निवसे ध्रुवम्। इति तन्त्रोक्तं लक्ष्मीकवचं सम्पूर्णम्। श्रीसूक्तम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। तां म आवह जातवेदो लक्ष्मीमनपगामिनीं। यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम्। अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं। श्रियं देवीमुपह्वये श्रीर्मा देवी जुषताम्। कांसोस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं। पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां। तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां ऋणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः। तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः। उपैतु मां देवसखः कीर्तिश्च मणिनासः। प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। क्षुत्पिपाशामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम्। अभूतिमसमृद्धिं च सर्वां निर्णुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टाङ्करीषिणीम्। ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियम्। मनसः काममाकुतिं वाचः सत्यमसीमहि। पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः। कर्दमेन प्रजाभूता मयि शम्भव कर्दम। श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिकिलितवस मे गृहे। निचदेवीं मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं। चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं। सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। तां म आवह जातवेदो लक्ष्मीमनपगामिनीं। यस्यां हिरण्यं प्रभूतं गावो दास्यो स्वान्विन्देयं पुरुषानहम्। यः शुचिप्रयतो भूत्वा जुह्यादाज्यमन्वहम्। श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत्। श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत्। श्रीसूक्तमहामन्त्रं सम्पूर्णम्। श्रीमहालक्ष्मीललितास्तोत्रम्। ध्यानम्। चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी। जगन्माता जीवदात्री नारायणी परमेश्वरी। व्यूहतेजोमयी ब्रह्मानन्दिनी हरिसुन्दरी। पाशाङ्कुशेक्षुकोदण्ड पद्ममालालसत्करा। दृष्ट्वा तां मुहुर्देवाः प्रणेमुर्विगतज्वराः। तुष्टुवुः श्रीमहालक्ष्मीं ललितां वैष्णवीं परां। श्रीदेवा ऊचुः
जय लक्ष्मी जगन्मातः जय लक्ष्मी परात्परे, जय कल्याणनिलये जय सर्वकलात्मिके, जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परमात्मिके, जय नारायणी शान्ते जय श्रीललिते रमे, जय श्री विजये देवीश्वरि श्रीदे जयार्धिदे, नमः सहस्रशीर्षायै सहस्राननलोचने, नमः सहस्रहस्ताब्ज पादपङ्कजशोभिते, अणोरणुतरे लक्ष्मी महतोऽपि महीयसी, अतलं ते स्मृतौ पादौ वितलं जानुनी तव, रसातलं कटिस्ते च कुच्छिस्थे पृथिवीमता, हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतं, दृशश्चन्द्रार्कदहना दिशः कर्णाभुजः सुराः, मरुतस्तु तवोक्ष्वासा वाचस्ते श्रुतयो मताः, क्रीडाते लोकरचना सखा ते परमेश्वरः, आहारस्ते सदानन्दो वासस्ते हृदयो हरेः, दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते, शिरोरुहाघनास्ते वैतारकाः कुसुमानि ते, धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव, यमाश्च नियमाश्चापि करपादनखास्तव, स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ, प्राणायामस्तव श्वासो रसना ते सरस्वती, महेरुहास्तेऽङ्गुरुहाः प्रभातं वसनं तव, आदौ दया धर्मपत्नी ससर्ज निखिलाः प्रजाः, हृतस्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा, इदानीं दृश्यसे ब्राह्मी नारायणी प्रियशङ्करी, नमस्तस्यै महालक्ष्म्यै गजमुख्यै नमो नमः, सर्वशक्त्यै सवद्धात्र्यै महालक्ष्म्यै नमो नमः, या ससर्ज विराजं च ततोजं विष्णुमीश्वरं, रुद्रं तथा सुराग्रयांश्च तस्यै लक्ष्म्यै नमो नमः, त्रिगुणायै निर्गुणायै हरिण्यै ते नमो नमः, यन्त्रतन्त्रात्मिकायै ते जगन्मात्रे नमो नमः, वाग्विभूत्यै गुरुतन्वै महालक्ष्म्यै नमो नमः, कम्भरायै सर्वविद्याभरायै ते नमो नमः, जया ललिता पाञ्चाली रमा तन्वै नमो नमः, पद्मावती रमाहंसे सुगुणज्ञाश्रियै नमः, नमः स्तुता प्रसन्नैवं छन्दयामास सद्वरैः, फलश्रुतिः। श्रीलक्ष्मी उवाच स्तावकामे भविष्यन्ति श्रीयशो धर्मसंभृताः, विद्याविनयसम्पन्ना निरोगा दीर्घजीविनः, पुत्रमित्रकलत्राढ्या भविष्यन्ति सुखसम्पदः, पठनाच्छ्रवणादस्य शत्रुभीतिर्विनश्यति, राजभीतिः कदनानि विनश्यन्ति न संशयः, भुक्तिं मुक्तिं भाग्यवृद्धिमुत्तमां च लभेन्नरः, भुक्तिं मुक्तिं भाग्यवृद्धिमुत्तमां च लभेन्नरः। श्रीमहालक्ष्मीललिता स्तोत्रं सम्पूर्णम्। श्रीलक्ष्मीकवचं श्रीगणेशाय नमः। विनियोगः। ॐ अस्य श्रीलक्ष्मीकवचस्तोत्रस्य श्री ईश्वरो देवता अनुष्टुप् छन्दः श्रीलक्ष्मीप्रीत्यर्थे पाठे विनियोगः। ॐ लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः, नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी, रामपत्नी तु प्रत्यङ्गे सदावतु समेश्वरी, विशालाक्षी योगमाया कौमारी चक्रिणी तथा, जयदात्री धनदात्री पाशाक्षमालिनी शुभा, हरिप्रिया हरिरामा जयङ्करी महोदरी, कृष्णपारायणा देवी श्रीकृष्णमनमोहिनी, जयङ्करी महारौद्री सिद्धिदात्री शुभङ्करी,
सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमुच्यतु। कवचं तन्महापुण्यं यः पठेद्भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात्। एतत् कवचस्य पठनं धनपुत्रविवर्धनं भीतिर्विनाशनं चैव त्रिषु लोकेषु कीर्तितं। भूर्जपत्रे समालिख्य रोचना कुङ्कुमेन तु धारणाद्गलदेशे च सर्वसिद्धिर्भविष्यति। अपुत्रो लभते पुत्र धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः। गर्भिणी लभते पुत्रं बन्ध्या च गर्भिणी भवेत् धारयेद्यपि कण्ठे च अथवा वामबाहुके। यः पठेन्नियतां भक्त्या स एष विष्णुवद् भवेत्। मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले। पठेद्वा पाठयेद्वापि शृणुयाच्छ्रावयेद्यपि सर्वपापविमुक्तस्तु लभते परमां गतिं। सङ्कटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा चारणमध्यतः। पठनाद्धारणादस्य जयमाप्नोति निश्चितम्। अपुत्रा च तथा बन्ध्या त्रिपक्षं शृणुयाद्यपि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनं। शृणुयाद्यः शुद्धबुद्ध्या 2 मासौ विप्रवक्त्रतः सर्वान् कामान् अवाप्नोति सर्वबन्धाद् विमुच्यते। मृतवत्सा जीववत्सा 3 मासं श्रवणं यदि रोगी रोगाद् विमुच्येत पठनान्मासमध्यतः। लिखित्वा भूर्जपत्रे च अथवा ताडपत्रके स्थापयेन्नियतं गेहे नाग्निचौरभयं क्वचित्। शृणुयाद्धारयेद्वापि पठेद्वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवताः। बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी आद्याशक्तिर्महालक्ष्मीर्भक्तानुग्रहकारिणी। धारके पाठके चैव निश्चला निवसे ध्रुवम्। धारके पाठके चैव निश्चला निवसे ध्रुवम्। इति तन्त्रोक्तं लक्ष्मीकवचं सम्पूर्णम्। श्रीसूक्तम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। तां म आवह जातवेदो लक्ष्मीमनपगामिनीं। यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम्। अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं। श्रियं देवीमुपह्वये श्रीर्मा देवी जुषताम्। कांसोस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं। पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां। तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः। तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः। उपैतु मां देवसखः कीर्तिश्च मणिनासः। प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। क्षुत्पिपाशामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम्। अभूतिमसमृद्धिं च सर्वां निर्णुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टाङ्करीषिणीम्। ईश्वरीं सर्वभूतानां तामिहोपहवये श्रियं। मनसः काममाकुतिं वाचः सत्यमसीमहि। पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः। कर्दमेन प्रजाभूता मयि शम्भवकर्दम। श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिकिलितवस मे गृहे। निचदेवीं मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं। चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह।
आर्द्रां यः कर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो स्वान्विन्देयं पुरुषानहं यः शुचिप्रयतो भूत्वा जुह्यादाज्यमन्वहम् श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रीसूक्तमहामन्त्रं सम्पूर्णम् श्रीमहालक्ष्मीललितास्तोत्रम् ध्यानं चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी जगन्माता जीवदात्री नारायणी परमेश्वरी व्यूहतेजोमयी ब्रह्मानन्दिनी हरिसुन्दरी पाशाङ्कुशेक्षुकोदण्डपद्ममालालसत्करा दृष्ट्वा तां मुहुर्देवाः प्रणेमुर्विगतज्वराः तुष्टुवुः श्रीमहालक्ष्मीं ललितां वैष्णवीं पराम् श्रीदेवाऊचुः जय लक्ष्मी जगन्मातः जय लक्ष्मी परात्परे जय कल्याणनिलये जय सर्वकलात्मिके जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परमात्मिके जय नारायणी शान्ते जय श्रीललिते रमे जय श्रीविजये देवीश्वरि श्रीदे जयार्धिदे नमः सहस्रशीर्षायै सहस्राननलोचने नमः सहस्रहस्ताब्जपादपङ्कजशोभिते अणोरणुतरे लक्ष्मी महतोऽपि महीयसी अतलं ते स्मृतौ पादौ वितलं जानुनी तव रसातलं कटिस्थे च कुच्छिस्थे पृथिवीमता हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतं दृशश्चन्द्रार्कदहना दिशः कर्णाभुजः सुराः मरुतस्तु तवोक्ष्वासा वाचस्ते श्रुतयो मताः क्रीडाते लोकरचना सखा ते परमेश्वरः आहारस्ते सदानन्दो वासस्ते हृदयो हरेः दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते शिरोरुहाघनास्ते वैतारकाः कुसुमानि ते धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव यमाश्च नियमाश्चापि करपादनखास्तव स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ प्राणायामस्तव श्वासो रसना ते सरस्वती महेरुहास्तेऽङ्गुरुहाः प्रभातं वसनं तव आदौ दया धर्मपत्नी ससर्ज निखिलाः प्रजाः हृतस्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा इदानीं दृश्यसे ब्राह्मी नारायणी प्रियशङ्करी नमस्तस्यै महालक्ष्म्यै गजमुख्यै नमो नमः सर्वशक्त्यै सवद्धात्र्यै महालक्ष्म्यै नमो नमः या ससर्ज विराजं च ततोजं विष्णुमीश्वरं रुद्रं तथा सुराग्रयाश्च तस्यै लक्ष्म्यै नमो नमः त्रिगुणायै निर्गुणायै हरिण्यै ते नमो नमः यन्त्रतन्त्रात्मिकायै ते जगन्मात्रे नमो नमः वाग्विभूत्यै गुरुतन्वै महालक्ष्म्यै नमो नमः कम्भरायै सर्वविद्याभरायै ते नमो नमः जया ललिता पाञ्चाली रमा तन्वै नमो नमः पद्मावती रमाहंसे सुगुणज्ञाश्रियै नमः नमः स्तुता प्रसन्नै वञ्छन्दयामास सद्वरैः फलश्रुतिः श्रीलक्ष्मी उवाच स्तावकामे भविष्यन्ति श्रीयशो धर्मसंभृताः विद्याविनयसम्पन्ना निरोगा दीर्घजीविनः पुत्रमित्रकलत्राढ्या भविष्यन्ति सुखसम्पदः पठनाच्छ्रवणादस्य शत्रुभीतिर्विनश्यति
राजभीतिः कदनानि विनश्यन्ति न संशयः। भुक्तिं मुक्तिं भाग्यवृद्धिमुत्तमां च लभेन्नरः। भुक्तिं मुक्तिं भाग्यवृद्धिमुत्तमां च लभेन्नरः। श्रीमहालक्ष्मीललिता स्तोत्रं सम्पूर्णम्। श्रीलक्ष्मीकवचम्। श्रीगणेशाय नमः। विनियोगः। ॐ अस्य श्रीलक्ष्मीकवचस्तोत्रस्य श्री ईश्वरो देवता अनुष्टुप् छन्दः श्रीलक्ष्मीप्रीत्यर्थे पाठे विनियोगः। ॐ लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः। नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी। रामपत्नी तु प्रत्यङ्गे सदावतु समेश्वरी। विशालाक्षी योगमाया कौमारी चक्रिणी तथा। जयदात्री धनदात्री पाशाक्षमालिनी शुभा। हरिप्रिया हरिरामा जयङ्करी महोदरी। कृष्णपारायणा देवी श्रीकृष्णमनमोहिनी। जयङ्करी महारौद्री सिद्धिदात्री शुभङ्करी। सुखदा मोक्षदा देवी चित्रकूटनिवासिनी। भयं हरतु भक्तानां भवबन्धं विमुच्यतु। कवचं तन्महापुण्यं यः पठेद्भक्तिसंयुतः। त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात्। एतत् कवचस्य पठनं धनपुत्रविवर्धनम्। भीतिर्विनाशनं चैव त्रिषु लोकेषु कीर्तितम्। भूर्जपत्रे समालिख्य रोचना कुङ्कुमेन तु। धारणाद्गलदेशे च सर्वसिद्धिर्भविष्यति। अपुत्रो लभते पुत्र धनार्थी लभते धनं। मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः। गर्भिणी लभते पुत्रं बन्ध्या च गर्भिणी भवेत्। धारयेद्यपि कण्ठे च अथवा वामबाहुके। यः पठेन्नियतां भक्त्या स एष विष्णुवद्भवेत्। मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले। पठेद्वा पाठयेद्वापि शृणुयाच्छ्रावयेद्यपि। सर्वपापविमुक्तस्तु लभते परमां गतिम्। सङ्कटे विपदे घोरे तथा च गहने वने। राजद्वारे च नौकायां तथा चारणमध्यतः। पठनाद्धारणादस्य जयमाप्नोति निश्चितम्। अपुत्रा च तथा बन्ध्या त्रिपक्षं शृणुयाद्यपि। सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनं। शृणुयाद्यः शुद्धबुद्ध्या 2 मासौ विप्रवक्त्रतः। सर्वान् कामान् अवाप्नोति सर्वबन्धाद् विमुच्यते। मृतवत्सा जीववत्सा 3 मासं श्रवणं यदि। रोगी रोगाद् विमुच्येत पठनान्मासमध्यतः। लिखित्वा भूर्जपत्रे च अथवा ताडपत्रके। स्थापयेन्नियतं गेहे नाग्निचौरभयं क्वचित्। शृणुयाद्धारयेद्वापि पठेद्वा पाठयेदपि। यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवताः। बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी। आद्याशक्तिर्महालक्ष्मीर्भक्तानुग्रहकारिणी। धारके पाठके चैव निश्चला निवसे ध्रुवम्। धारके पाठके चैव निश्चला निवसे ध्रुवम्। इति तन्त्रोक्तं लक्ष्मीकवचं सम्पूर्णम्। श्रीसूक्तम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां। चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। तां म आवह जातवेदो लक्ष्मीमनपगामनीं। यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम्। अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं। श्रियं देवीमुपह्वये श्रीर्मा देवी जुषताम्। कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं। पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां।
तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां ऋणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिनासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपाशामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टाङ्करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवये श्रियम् मनसः काममाकुतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि शम्भवकर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिकिलितवस मे गृहे निचदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावः आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावः तां मावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो स्वान्विन्देयं पुरुषानहं यः शुचिप्रयतो भूत्वा जुह्यादाज्यमन्वहम् श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रीसूक्तमहामन्त्रं सम्पूर्णम्।